येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारम्बररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कारः। व्याकरणसिद्धान्तकौमुदीयं विरच्यते। तत्र षष्ठी प्रकरणे वयं जाति निप्रहण नाटक्राथ पिशां हिंसायाम् इति सूत्रपर्यन्तं पठितवन्तः। स एव विषयः इदानीम् अनुवर्तते। तत्र यदा सम्बन्धसामान्यविषये षष्ठी अनन्तरं प्रतिपदविधानम् इति विषयद्वयं तत्र अग्रेपि अनुवर्तते। तत्र अस्मिन् प्रकरणे अग्रिमं सूत्रमस्ति व्यवहृपणोः समर्थयोः इति अग्रिमं सूत्रम्। व्यवहृपणोः समर्थयोः इति एकक्षरम्। व्यवहृपणोः समर्थयोः इति अग्रिमं सूत्रमस्ति। तत्र पश्यामः वयं पदद्वयं व्यवहृपणोः अनन्तरं समर्थयोः इति। तत्र सिद्धान्तकौमुद्यां तत्र पश्यामः। व्यवहृपणोः समर्थयोः इति पदं सूत्रम्। विश्च अवश्च तयोः इतरेतरयोगद्वन्द्वः व्यवौ इति भवति। तौ पूर्वौ यस्य सः इति व्यवः इति भवति। व्यवः च पण च तयोः इतरेतरयोगद्वन्द्वः व्यवहृपणौ इति तस्य विग्रहवाक्यं भवति। पुनरेकवारं विश्च अवश्च तयोः इतरेतरयोगद्वन्द्वः व्यवौ इति। तौ पूर्वौ यस्य सः इति व्यवः इति भवति। व्यवः च पण च व्यवः च पण च तयोः इतरेतरयोगद्वन्द्वः व्यवहृपणौ इति तस्य विग्रहवाक्यं भवति। व्यवहृपणौ इति अस्ति। तयोः इति व्यवहृपणोः इति षष्ठी द्विवचनं। समर्थयोः इति षष्ठी द्विवचनं। समः अर्थः ययोः तौ इति समर्थौ तयोः इति समर्थयोः इति विग्रहवाक्यं। तत्र समः अर्थः ययोः तौ इति तत्र समर्थौ इति। अनन्तरं तत्र किमस्ति एवं समर्थयोः इति कर्मणि षष्ठी इति अनुवर्तते। तत्र कर्मणि इति अधिकर्थदेयेषां कर्मणि इति सूत्रात् कर्मणि इत्यनुवर्तते। तदनन्तरं पुनः षष्ठीशेषे इति च अनुवर्तते। एवं तत्र अनुवृत्तिः भवति। तर्हि सूत्रस्य तत्र अर्थः एवमस्ति। द्यूते तत्र व्यवहृपणोः समर्थयोः इति उक्तम्। व्यवहृपणोः समर्थयोः इत्युक्ते वि अव पूर्वक कृ धातु पण धातु एतयोः द्वयोः यत्र समानार्थः भवति समानार्थकप्रयोगः भवति
तत्र एतयोः द्वयोः अपि धातोः भिन्न भिन्न अर्थाः सन्ति। एतौ द्वौ अपि नानार्थाः धातवः। तर्हि तत्र यत्र समानः अर्थः भवति एतयोः द्वयोः धातोः, तत्र तस्मिन् अर्थे तत् केवलम् एकत्रैव भवति, उभयत्र भवति। कुत्र कुत्र द्यूते, यत्र द्यूतसम्बन्धिविषयः भवति द्यूते, अनन्तरं क्रयविक्रयव्यवहारे, क्रयविक्रयव्यवहारः अनन्तरं द्यूतः इति उभयत्र अनयोः धातोः तुल्यार्थता इति तत्र सूत्रार्थः तु एवमस्ति। व्यवहृ अनन्तरं पण इत्येतयोः समर्थयोः समानार्थयोः कर्मणि कारके षष्ठी विभक्ति भवति। तत्रापि कर्मणि किं भवति, तत्र षष्ठी विभक्ति भवति इत्यर्थः। कर्मार्थे षष्ठी विभक्ति भवति सम्बन्धसामान्य विवक्षायाम् इत्यर्थः। कुत्र कयोः धातोः प्रयोगे, वि अव पूर्वक हृ धातोः प्रयोगे, अनन्तरं पण धातोः प्रयोगे। तर्हि सर्वेषु अर्थेषु भवति वा? न भवति। एतयोः द्वयोः धातोः यत्र समानः अर्थः अस्ति तत्रैव समानः अर्थः उभयत्र भवति एतयोः। कुत्र कुत्र? एकं तु क्रयविक्रयव्यवहारार्थेपि व्यवहारः इति भवति, पणनम् इति उभयोरपि अर्थः अस्ति क्रयविक्रयव्यवहारः। द्यूतार्थेपि व्यवहारः इति शब्दः भवति, पणनम् इत्यस्यापि शब्दः। तर्हि एवम् अर्थद्वये, अर्थात् तत्र पणते इत्यादि प्रयोगः अस्ति। शतस्य पणते इत्युक्ते शतस्य क्रयविक्रयव्यवहारं करोति इत्यर्थः, अथवा शतस्य व्यवहरति इत्युक्ते एवं शतस्य क्रयविक्रयव्यवहारं करोति इति एकः अर्थः। द्यूतेपि अस्ति, द्यूतेपि तत्र शतस्य पणते इत्युक्ते सः द्यूतक्रीडायां शतरूप्यकाणि स्थापयित्वा द्यूतक्रीडां करोति इत्यर्थः भवति। अथवा शतस्य पणनम् इति उभयत्रापि तस्मिन् अर्थे, अर्थात् पणधातोः अनन्तरं वि अव उपसर्गपूर्वक हृ धातोः विषयद्वये अर्थद्वये समानता अस्ति। एकः अर्थः द्यूतः, अपरः अर्थः क्रयविक्रयव्यवहारः। तर्हि एतयोः अर्थयोः समर्थयोः समानार्थयोः कर्मणि कारके षष्ठी विभक्तिः भवति इति तस्य सूत्रस्य अर्थः। तत्र एवमस्ति, तदेव तत्र अत्र सिद्धान्तकौमुद्यामपि वयं पश्यामः, शेषे कर्मणि षष्ठी स्यात् इति। तत्र पूर्वं तु व्यवहृपणोः समर्थयोः शेषे कर्मणि षष्ठी स्यात् इति सूत्रार्थः। द्यूते क्रयविक्रयव्यवहारे च अनयोः तुल्यार्थता इत्यपि तत्र उक्तमस्ति इति एषः विषयः समानः। तरह वि उपसर्गपूर्वक अवधातु तस्य उदाहरणमस्ति शतस्य व्यवहरणम् इति, तत्र उदाहरणमस्ति शतस्य व्यवहरणम् इति तस्य उदाहरणरूपेण तत्र वयं पश्यामः। अत्र बालमनोरमायां तत्र पश्यतु, एवमस्ति, व्यवहृपणोः शेषपूरणेन सूत्रं व्याचष्टे शेषे कर्मणि षष्ठी स्यात् इति, समौ तुल्यौ अर्थौ ययोः इति विग्रहः। एतत् मया उक्तं, विग्रहवाक्यम् उक्तं। शगन्त्वादितु पररूपं समासः विषये। एकार्थकस्य व्यवहृपूर्वककृञ्धातोः पणधातोश्च कर्मणि शेषत्वेन विवक्षिते षष्ठी स्यात् इत्यर्थः। सूत्रार्थः अपि अस्माभिः प्रतिपादितः। समानार्थस्य इत्यस्य स्थाने एकार्थकस्य व्यवहृ कृञ्धातोः पणधातोश्च कर्मणि शेषत्वेन विवक्षिते षष्ठी स्यात् इत्यर्थः। इदमपि समासनिवृत्त्यर्थमेव। यदा प्रतिपदविधाना षष्ठी न समस्यते इति वयं पूर्वं ज्ञातवन्तः। प्रतिपदविधाना षष्ठी न समस्यते इति नियमानुसारम् अत्रापि इदमपि सूत्रं किमर्थं? समासनिवृत्त्यर्थमेव। अत्रापि समासः न भवति। तत्र एवं प्रश्नः अस्ति, ननु पण व्यवहारे स्तुतौ च। पण धातु, पण धातु कस्मिन् कस्मिन् अर्थे अस्ति? पण धातोः अर्थः अस्ति पण व्यवहारे
स्तुतौ च इति पणधातुः स्तुतावपि वर्तते, न तु व्यवहार एव। तत्कथनम् अनयोः एकार्थकत्वम् इत्यतः आह द्यूते इति। तस्मादेव तत्र एवं व्यवहारार्थः अपि पणधातोः अस्ति, अनन्तरं स्तुति अर्थः अपि तत्र अस्ति। तर्हि उभयत्रापि एतद् भवति वा? न भवति। यत्र समानार्थः भवति इति तदर्थमेव उक्तं व्यवहार पण एतयोः द्वयोः यत्र समानार्थः भवति तत्रैव भवति इति। व्यवहारे एव तत्कथम् अनयोः एकार्थकत्वम् इत्यतः द्यूते। तर्हि तत्र उक्तं द्यूते इति अक्षैः क्रीडने क्रयविक्रयकमूल्यसंवादे च अनयोः व्यवहपणोः एकार्थकत्वम् इत्यर्थः इति उभयत्र भवति। कुत्र कुत्र? द्यूते अक्षैः क्रीडने, तथा च एतादृशं व्यवहारार्थकयोरिति फलति इति भावः। उदाहरणं शतस्य व्यवहरणम् इति तत्र एकम् उदाहरणम्, अथवा शतस्य पणनम् इति उदाहरणद्वयं दत्तमस्ति। तत्र शतस्य व्यवहरणम् इत्यपि अस्ति, शतस्य पणनम् इत्यपि अस्ति। तत्र एवं कः अर्थः तस्य? द्यूतव्यवहारेण अथवा क्रयविक्रयव्यवहारेण वा शतं गृह्णाति इत्यर्थः। शतं गृह्णाति इत्यर्थः। तर्हि शतम् इति कर्म अस्ति वस्तुतः, अर्थात् व्यवहरणम् इत्यत्र फलाश्रयः अस्ति शतं, पणनम् इत्यत्रापि फलाश्रयः अस्ति शतं। तर्हि शतं वस्तुतः कर्म, परन्तु कर्मणः तत्र विवक्षा नास्ति। सम्बन्धसामान्यविवक्षायां तत्र किं भवति? शतस्य इति अनेन सूत्रेण षष्ठी भवति। एवं शतस्य व्यवहरणम् अनन्तरं पणनम् इति। तत्र एवं तत्र आशयः एवमस्ति, कर्मीभूत शतसम्बन्धी अक्षक्रीडनेन ग्रहणम् अथवा क्रयविक्रयकमूल्यविसंवादेन ग्रहणम् इत्यर्थः। तर्हि एवं तत्र ग्रहणं भवति इति तस्य आशयः। शतस्य व्यवहरणं, शतस्य पणनम् इति। तत्र अर्थः स्पष्टः अस्ति। वस्तुतः शतम् इति कर्म अस्ति तत्र, परन्तु कर्मणः विवक्षा नास्ति, कर्मणि अत्र षष्ठी भवति इत्यर्थः। तत्र एवं तत्र पुनः वैशिष्ट्यं नाम शतस्य व्यवहरणम् अनन्तरं शतस्य पणनम् इत्यत्र समासः न भवति। तत्र समासः न भवति। तत्र शतव्यवहरणम् इति वा शतपणनं वा इति अनेन सूत्रेण तत्र षष्ठी विधीयते, तर्हि तत्र न भवति। तत्र शतस्य व्यवहरणम् इति व्यस्तमेव भवति, शतस्य पणनम् इति व्यस्तमेव भवति। तत्र प्रतिपदविधाना षष्ठी न समस्यते इति नियमानुसारं तत्र षष्ठी कारणेन तत्र समासः न भवति इति ज्ञातम्। इदानीम् अग्रे पदकार्यं प्रतिपादयति। पदकृत्यं तत्र किमस्ति? समर्थयोः इति किमर्थम् इति प्रश्नः। तदेव समर्थयोः किमिति इति प्रश्नः। तत्र व्यवहारार्थकयोरिति किमर्थम् इत्यर्थः इति। समर्थयोः इति तत्र समर्थयोः इति द्वयोः किमर्थम् इति, तत्र केवलं व्यवहारार्थकयोः इति किमर्थम् इति। तस्य उत्तरमुक्तं प्रत्युदाहरणरूपेण। प्रत्युदाहरणे तत्र एवमस्ति, यत्र द्यूते क्रयविक्रयव्यवहारे यत्र भवति तत्रैव वस्तुतः एवं भवति। अन्य अर्थेषु व्यवहारशब्दस्य अन्यः अपि अर्थः अस्ति, तस्मिन् अर्थे तु किं नास्ति, अनेन सूत्रेण षष्ठी विभक्ति न भवेत् इति। तत्र व्यवहार यथा पश्यतु, उदाहरणं शलाकाव्यवहारः इति एकं वाक्यं पदमस्ति। शलाकाव्यवहारः इत्युक्ते तत्र शलाकाव्यवहारः इत्यस्य अर्थः गणना इत्यर्थः। गणनं करोति। शलाकाव्यवहारः इत्यस्य अर्थः अस्ति एकः प्रयोगः, तत्र गणना इत्यर्थः। तत्र वस्तुतः कर्मीभूतशलाकासम्बन्धी गणनेति फलितम् इति। तत्र शलाकाम् उपयुज्य कामपि गणनां करोति, तस्य विषये व्यवहारः इति शब्दः। तत्र व्यवहारशब्दस्य अर्थः गणना इति अस्ति। तत्र कः अर्थः नास्ति, न द्यूतविषयकव्यवहारः अपि नास्ति, तत्र तु क्रयविक्रयव्यवहारः अपि नास्ति। तत्र तु केवलं किमस्ति, तत्र शलाकाव्यवहारः इत्यस्य
तत्र अर्थ आशयः दत्तः। एवं कर्मीभूत शलाका संबंधी गणना इति फलितं। शलाकायाः गणना इत्यर्थः तत्र। तत्र तत्र षष्ठी विभक्ति भवति, षष्ठी तु भवत्येव, परन्तु तत्र षष्ठी शेषषष्ठी भवति। तत्र शेषषष्ठी भवति इति कृत्वा तत्र समासः भवति। तस्मादेव शलाका व्यवहारः इति। शलाकायाः व्यवहारः इति शलाका व्यवहारः इति तत्र समासः भवति। तत्र वैशिष्ट्यं नाम तत्र व्यवहारः क्रयविक्रयव्यवहारार्थः वा द्यूतव्यवहारार्थः वा अत्र नास्ति। तद् मा भवतु इति कृत्वा सूत्रे समर्थयोः इति पदं दत्तमस्ति। तत्र समानार्थकयोः इति एकत्रैव समानार्थकता अस्ति। कस्य? व्यवहार अनन्तरं पण, एतयोः, अन्यत्र नास्ति। तर्हि तद्विहाय अन्येषु स्थानेषु तत्र किं न भवति? तत्र एषा षष्ठी न भवति। इत्युक्ते अत्र व्यवहृपणोः समर्थयोः इति सूत्रेण विहिता षष्ठी न भवति, शेषषष्ठी तु भवति। शेषषष्ठी भवति चेत् तत्र समासः भवति, प्रतिपदविधानषष्ठी समासः न भवति इति भेदः। पुनः पणधातोः अपि तत्र एवं तत्र प्रत्युदाहरणाय इतोपि एकमस्ति। यदि व्यवहारस्य प्रत्युदाहरणम् उक्तं, तदनन्तरम् इदानीं पणनम् इत्यस्य प्रत्युदाहरणं वदति। ब्राह्मणपणनम् इति। ब्राह्मणपणनम् इति तत्र एकमस्ति। ब्राह्मणपणनम् ब्राह्मणपणनम् इत्यत्र किमस्ति? ब्राह्मणपणनम् इत्यत्र ब्राह्मणस्य स्तुतिः इत्यर्थः। ब्राह्मणपणनम् इति ब्राह्मणस्य पणनम् इति ब्राह्मणपणनम्। अत्र पणतेः प्रत्युदाहरणम् इति अस्ति। पणतेः प्रत्युदाहरणम् इति तत्र अस्ति। तत्रापि एवमेव अस्ति। किमस्ति? पणतेः अत्र पणिः न व्यवहारार्थः इत्याह, स्तुतिरित्यर्थः। वस्तुतः कर्मीभूत ब्राह्मणसम्बन्धिनी स्तुतिरित्यर्थः। अत्रापि अस्ति एव समास इति भावः इति। अत्रापि समासः भवति। किमर्थम्? अत्रापि षष्ठी अनेन सूत्रेण नास्ति। अत्रापि षष्ठी किमस्ति? ब्राह्मणस्य पणनम् इत्यत्र पण धातोः व्यवहारार्थः नास्ति। तत्र पण धातोः अर्थः स्तुतिः। तर्हि तत्र कथमस्ति? ब्राह्मणस्य पणनम् इति शेषषष्ठी। ब्राह्मणस्य पणनम् इति शेषषष्ठी भवति इति कृत्वा तत्र किं भवेत्? तत्र समासः भवति। ब्राह्मणस्य पणनं शेषषष्ठी अस्ति, शेषषष्ठी समासनिषेधः नास्ति, समासः भवति। तदेव तत्र उक्तम्। अत्रापि अस्ति एव समासः इति भावः। अत्रापि समासः भवति इति तस्य आशयः। एवं तत्र एतस्य प्रत्युदाहरणानि। तर्हि उदाहरणानि प्रत्युदाहरणानि च अत्र अस्माभिः चर्चितानि। उदाहरणार्थं तत्र कानि वाक्यानि आगतानि? शतस्य व्यवहरणं, शतस्य पणनम् इति। उभयत्रापि अनेन सूत्रेण षष्ठी, प्रतिपदविधाना षष्ठी, तस्मात् समासः नास्ति। द्वितीयं प्रत्युदाहरणं व्यवहारः इत्यस्य शलाका व्यवहारः। तत्र शलाका वस्तुतः कर्म, परन्तु तत्र किमस्ति? सम्बन्धमात्रविवक्षायां षष्ठी, षष्ठीशेषे इति सूत्रेण तत्र षष्ठी, तस्मात् शलाकायाः व्यवहारः, शलाका व्यवहारः, परन्तु तत्र किमस्ति? शेषषष्ठी इति कृत्वा तत्र समासः भवति, शलाका व्यवहारः। द्वितीयं प्रत्युदाहरणं पणधातोः ब्राह्मणस्य पणनम् इति अस्ति। तत्रापि कर्मीभूतः ब्राह्मणः, शेषत्वविवक्षायां तत्र षष्ठीशेषे इति सूत्रेण तत्र भवति। अनेन सूत्रेण न भवति, शेषे षष्ठी इति सूत्रेण भवति इति कृत्वा तत्रापि समासः भवति। तस्मात् ब्राह्मणपणनम् इति समस्तपदं तत्र प्रत्युदाहरणरूपेण दत्तमस्ति इति एतावदस्ति एतस्य सूत्रस्य विवरणम्। एतावत् दृष्ट्वा वयम् अग्रे गच्छामः। अग्रिमं सूत्रमस्ति दिवः तदर्थस्य इति। अग्रिमं सूत्रम् दिवः तदर्थस्य इति अस्ति। अग्रिमं सूत्रमस्ति।
तत्र दिवः तदर्थस्य इति दिव धातुः अस्ति। दिव धातु भवन्तः जानन्ति, दिव धातोः बहवः अर्थाः सन्ति। दिव धातोः बहवः अर्थाः सन्ति। एकक्षणम्। तर्हि तत्र एवमस्ति, पश्यतु, वयं दिव धातुम् एकवारं पश्यामः। दिव धातु पश्यतु, दिव धातोः बहवः अर्थाः। के के अर्थाः सन्ति? दिव, क्रीडा, विजिगीषा, व्यवहार, द्युति, स्तुति, मोद, मद, स्वप्न, कांति, गतिषु इति सूत्र इति धातोः अर्थः। एतेषु अर्थेषु दिव धातोः प्रयोगः भवति। तत्र दीव्यति इति रूपं भवति, भवन्तः जानन्ति। दीव्यति इति शब्दं तु जानन्ति। तत्र एवं एतावन्तः अर्थाः सन्ति। क्रीडा, विचिकीषा, व्यवहार, द्युति, स्तुति, मोद, मद, स्वप्न, कांति, गतिषु इति अस्ति। तत्र किमुक्तं? दिवः तदर्थस्य इति उक्तं। तदर्थस्य इति पूर्वस्मिन् सूत्रे यः अर्थः उक्तः तस्मिन् अर्थे प्रयुज्यमानः दिव धातुः। दिवः तदर्थस्य इति अस्ति। दिवः इति दिव धातोः इति षष्ठी एकवचनं। तदर्थस्य इति सः व्यवहारः अर्थः यस्य, सः तदर्थस्य इति। तदर्थस्य इति पूर्वोक्तसूत्रस्य स्मरणं करोति। तदर्थस्य, तस्य अर्थस्य स व्यवहारः अर्थः। पूर्वोक्तसूत्रे व्यवहारः अर्थः उक्तः खलु, सः अर्थः। सः व्यवहारः अर्थः यस्य सः तदर्थः इति अस्ति। सः व्यवहारः अर्थः यस्य सः इति तत्र अस्ति। व्यवहारार्थस्य च दिवः कर्मणि षष्ठी स्यात्। अर्थात् व्यवहृपण समानार्थस्य दीव्यतेः इति। तत्र पश्यतु, सः अर्थः अत्रापि अस्ति। पश्यतु, व्यवहारार्थः दिवधातोः अपि व्यवहारार्थः अस्ति। दिवधातोः अपि व्यवहारार्थः अस्ति। तस्य आशयः कः? व्यवहारार्थे यत्र दिवधातोः प्रयोगः भवति, अर्थात् द्यूते क्रयविक्रये वा यत्र कुत्रापि तत्र भवति, तर्हि व्यवहृपणोः समर्थयोः इति सूत्रे पठित अर्थस्य तुल्यार्थक इत्युक्ते वि अवपूर्वक कृधातु पणधातु तयोः यः अर्थः तत्र उक्तः समानार्थः, तस्मिन्नेव अर्थे प्रयुज्यमानस्य दिवधातोः प्रयोगे तत्र किं भवति? तत्रापि कर्मणि षष्ठी स्यात् इति। अत्र अनुवृत्तिः अस्ति व्यवहृपणोः समर्थयोः इति सूत्रात् व्यवहृपणोः इति अनुवर्तते। व्यवहृपणोः तदर्थस्य दिवः कर्मणि शेषे षष्ठी स्यात् इति सूत्रार्थः। अधिकर्थते येषां कर्मणि इति सूत्रात् कर्मणि इति अनुवर्तते। तदनन्तरं पुनः शेषे षष्ठी इत्यपि अस्ति। तर्हि एवं तत्र अनुवृत्तयः। काशिकायां पश्यतु, व्यवहृपणि समानार्थस्य दीव्यतेः कर्मणि षष्ठी विभक्तिः भवति इति सूत्रार्थः। व्यवहृपणि समानार्थस्य दीव्यतेः कर्मणि षष्ठी भवति इति। अर्थात् समानार्थस्य व्यवहारार्थस्य दिवधातोः प्रयोगे कर्मणि षष्ठी भवति। पूर्वोक्तप्रकारेण सर्वं समानमेव अस्ति। द्यूतार्थस्य क्रय रूप व्यवहारार्थस्य च दिवः किं भवति? कर्मणि षष्ठी स्यात् इति तत्र सिद्धान्तकौमुद्यां स्पष्टं दत्तमस्ति इति सूत्रार्थं। तत्र सूत्रार्थं पश्यतु। व्यवहार कस्य कस्य अर्थस्य? द्यूतार्थस्य द्यूतव्यवहारार्थस्य क्रय रूप व्यवहारार्थस्य च दिवः दिवधातोः
कर्मणि षष्ठी स्यात्। विषयः समानः अत्रापि प्रतिपदविधाना षष्ठी अस्ति, प्रतिपदविधाना षष्ठी अस्ति इति कृत्वा अत्रापि समासः न भवति, शतस्य दीव्यति इति व्यस्तमेव तत्र तिष्ठति, व्यस्तमेव तत्र भवति इति तस्य आशयः। तत्रापि एवमेवं नियमः ज्ञातव्यः। तत्र उदाहरणाय तत्र एवमस्ति, तत्र उदाहरणानि वयं पश्यामः। उदाहरणेषु शतस्य एकमेव उदाहरणमस्ति, शतस्य दीव्यति इति उदाहरणमस्ति। शतस्य दीव्यति इति तत्र उदाहरणं। शतस्य दीव्यति इति उदाहरणे तत्र कथं भवति इति विवरणं बालमनोरमायां पश्यामः। तत्र पश्यतु, सूत्रविवरणं तु मया कृतं, तत्सर्वम् अत्र भवन्तः द्रष्टुं शक्नुवन्ति। पूर्वसूत्रे निर्दिष्ट व्यवहृपणोः तच्छब्देन परामर्श्यते, तयोः व्यवहृपणोः अर्थ एव अर्थः यस्येति विग्रहः, द्यूतम् अक्षक्रीडनेन ग्रहणम् अर्थः दिव इति विग्रहः, क्रयेति क्रय विक्रयण व्यवहार मूल्य विसंवादो अर्थः यस्य दिवः इति बहुव्रीहिः। तत्र एतत् सर्वमुक्तं। क्रय तत्र सूत्रार्थे क्रय विक्रय व्यवहारः इति द्यूतार्थस्येति सूत्रे अत्र द्यूतार्थस्य इति दत्तं, तस्य विवरणमस्ति। द्यूतार्थस्य इति अत्र दत्तमस्ति, तस्य विवरणं बालमनोरमायां किं कथयति, तत्र द्यूतम् अक्षक्रीडनेन ग्रहणम् अर्थः यस्य इति विग्रहः, तदनन्तरं क्रय विक्रय रूप व्यवहारार्थस्य इति क्रयेति क्रय विक्रय विषयक सूचक मूल्य विसंवादो अर्थः यस्य दिवः इति बहुव्रीहिः इति अस्ति। तर्हि एतेषु अर्थेषु तत्र भवति कर्मणि षष्ठी इति इह शेष इति नानुवर्तते व्याख्यानात् इति, तथा च तत्र एवमस्ति, समासस्य विषयः अत्रापि अस्ति, तत्र समासः तु न भवति। तदनन्तरं पुनः एतस्य उदाहरणं पश्यामः, अन्यत् किञ्चित्, शतस्य दीव्यति इति, शतम् अक्षक्रीडनेन क्रय विक्रयक मूल्य विसंवादेन वा गृह्णाति इत्यर्थः। तस्य एवमस्ति, पूर्वोक्तार्थः शतम् अक्षक्रीडनेन गृह्णाति इति वा अर्थः भवति। शतस्य शतस्य दीव्यति इत्युक्ते अर्थात् कोऽपि अक्षक्रीडां कृत्वा शतं गृह्णाति, प्राप्नोति इत्यर्थः स्वीकरोति। अन्यथा क्रय विक्रयक मूल्य विसंवादेन वा गृह्णाति इत्यर्थः अत्र शेष इत्यनुवर्तते। तत्र एवमस्ति, अत्रापि विषये एवमेवम् अस्माभिः ज्ञातव्यं। तत्र समासः न भवति इति अस्माभिः ज्ञातव्यं। शतस्य दीव्यति इति भवति। तदर्थस्य किम् इति प्रश्नः। तदर्थस्य किम् इति अस्ति। सूत्रे दिवः तदर्थस्य इति किमर्थम् इति तदर्थस्य इति एतदर्थमस्ति। व्यवहार इतरार्थेषु दिवधातोः बहवः अर्थाः सन्ति। तर्हि तत्र व्यवहारार्थं त्यक्त्वा पश्यतु, अत्र व्यवहारार्थं त्यक्त्वा क्रीडार्थे वा विजिगीषार्थे वा द्युति वा स्तुति मोद मत स्वप्न कान्ति एतेषु अर्थेषु यदि दिवधातोः प्रयोगः भवति तत्र अयं नियमः न भवति। तदर्थमेव सूत्रे किमुक्तं, तदर्थस्य इति उक्तं। तदर्थस्य इति केवलं व्यवहारार्थस्य इति तत्र उक्तम्। अन्यथा किं न भवति स्म, अन्यथा सर्वेषु अर्थेषु अपि अयं नियमः भवति स्म। तर्हि तथा न भवेत् इति दर्शयितुं सूत्रे व्यवहार इति तदर्थ इति प्रयोगः कृतः। तेन दिवधातोः व्यवहारेतर अर्थेषु यथा प्रयुज्यते तत्र किं न भवति, तत्र एतत् न भवति। किम्, अयं नियमः तत्र न भवति इति तस्य आशयः। एवं तस्य विवरणमस्ति। तावदेव तत्र विवरणस्य आवश्यकता अस्ति। तत्र पुनः प्रत्युदाहरणमपि दत्तमस्ति। ब्राह्मणं दीव्यति इति प्रत्युदाहरणमस्ति। ब्राह्मणं दीव्यति इत्यस्य कः अर्थः? ब्राह्मणं दीव्यति इत्यस्य ब्राह्मणं स्तौति इत्यर्थः। ब्राह्मणं दीव्यति, अत्र दीव्यति इति स्तुति अर्थे प्रयुक्तः।
तत्र अयं नियमः ब्राह्मणस्य दीव्यति इति प्रयोगः न भवति। किमर्थं न भवति? तस्य आशयः एवमस्ति, तत्र स्तौति इत्यर्थः, तत्र व्यवहारार्थः नास्ति। यत्र व्यवहारार्थः भवति तत्रैव अयं नियमः भवति, अन्यत्र न भवति इति तस्य आशयः। एतावदेव तस्य विवरणमस्ति। दिवः तदर्थस्य इति सूत्रस्य विवरणम् अत्र सम्पन्नम् इति तावदेव। तदनन्तरं पुनः इदानीं दिवधातोः एव विषयः, दिवधातोः एव विषयः किञ्चित् अग्रे गच्छति। तत्र एवमस्ति, विभाषोपसर्गे इति अग्रिमं सूत्रम्। विभाषोपसर्गे इति अस्ति। विभाषा अनन्तरम् उपसर्गे इति द्विपदं सूत्रमस्ति। विभाषा उपसर्गे इति द्विपदं सूत्रम्। विभाषा इति प्रथमा एकवचनम्, उपसर्गे इति सप्तमी एकवचनम्। तत्र पूर्वयोगापवादः इति उक्तम्। पूर्वयोगापवादः इत्युक्ते पूर्वसूत्रस्य अपवादः एषः। तत्र एवमस्ति, पूर्वसूत्रे व्यवहारार्थक दिवधातोः विषये उक्तम्। व्यवहारार्थक दिवधातोः प्रयोगे षष्ठी भवति, कर्मणि षष्ठी भवति इति उक्तम्। अस्मिन् सूत्रे किञ्चित् विशेषः अस्ति। उपसर्गयुक्त दिवधातोः प्रयोगः। व्यवहारार्थकः दिवधातु, परन्तु उपसर्गसहितः यदि भवति तत्र विकल्पेन षष्ठी भवति कर्मणि इति अस्ति वैकल्पिकः नियमः। तस्मादेव तत्र पश्यतु, विभाषोपसर्गे इत्यत्र अनुवृत्तिः अस्ति। दिवः इति अनुवर्तते, तदर्थस्य इति अनुवर्तते, कर्मणि इति अनुवर्तते, शेषे षष्ठी इति च अनुवर्तते। दिवः तदर्थस्य इति पूर्णं सूत्रम् अनुवर्तते। दिवः तदर्थस्य इति पूर्णं सूत्रम्। अधिकर्थदयेषां कर्मणि इति सूत्रात् कर्मणि इति अनुवर्तते, शेषे षष्ठी इति अनुवर्तते। तत्र पूर्वसूत्रार्थः तदेव अत्र स्वीकरणीयः। व्यवहारार्थक दिवधातोः प्रयोगे कर्मणि षष्ठी स्यात् इति वयं पठितवन्तः। तेन सह किं भवति? अत्र अपवादः अस्ति। किम्? उपसर्गपूर्वक दिवधातुः। व्यवहारार्थकस्य उपसर्गपूर्वक दिवधातोः प्रयोगे कर्मणि विकल्पेन षष्ठी स्यात् इत्यर्थः। विकल्पेन तत्र षष्ठी भवति इत्याशयः। पश्यतु, अत्र उपसर्गे सति व्यवकृपणार्थस्य दिवः कर्मणि षष्ठी वा स्यात् इत्यर्थः इति सूत्रार्थः अत्र दत्तः। अत्र सिद्धान्तकौमुद्यां तु अर्थः न दत्तः, विशेषतया पूर्वयोगापवादः इति उक्तः। अत्र तस्य अर्थः बालमनोरमायां तत्र स्पष्टं दत्तमस्ति। किमस्ति? तत्र उपसर्गे सति व्यवहृपणार्थस्य दिवधातोः दिवः कर्मणि षष्ठी वा स्यात् इति सूत्रार्थः। उपसर्गे सति, उपसर्गसहित व्यवहृपणार्थस्य दिवः, व्यवहारार्थकस्य पण तत्समानं, तत्पूर्वमुक्तं व्यवहारार्थः इति दिवः कर्मणि षष्ठी वा स्यात्। तेन किं भवति? तेन रूपद्वयं भवति। तत्र उदाहरणं पश्यतु। शतस्य प्रतिदीव्यति इत्यपि उदाहरणमस्ति, शतं प्रतिदीव्यति इत्यपि उदाहरणमस्ति। शतस्य प्रतिदीव्यति, शतं प्रतिदीव्यति इति वैकल्पिकमस्ति। प्रति इति उपसर्गसहित दिवधातु, व्यवहारार्थकः। व्यवहारार्थकः दिवधातुः उपसर्गसहितः अस्ति। तर्हि किं भवति? विकल्पेन षष्ठी भवति कर्मणि। विकल्पेन षष्ठी भवति चेत् तत्र शतस्य इति भवति। षष्ट्यभावपक्षे कर्तुरीप्सिततमं कर्म इति सूत्रेण तत्र कर्मसंज्ञा भवति द्वितीया भवति, कर्मणि द्वितीया इति कर्मणि द्वितीया।
तत्र एवं तत्र शतस्य प्रतिदीप्यति शतं प्रतिदीप्यति इति तत्र एवं शब्दद्वयं वाक्यद्वयं तत्र भवति। शतस्य प्रतिदीप्यति शतं प्रतिदीप्यति इति वाक्यद्वयं तत्र एकवाक्येन तत्र दत्तमस्ति। तावदेव एतद् अत्यन्तं लघुसूत्रं सरलं सूत्रं च। तत्र विशेषतया किं भवति पूर्वसूत्रस्य अपवादः एषः इत्युक्ते दिवः तदर्थस्य इत्यस्य अपवादः एषः अस्ति। इत्युक्ते तत्र प्रति इति उपसर्गसहित दिवधातोः प्रयोगे एवं भेदः भवति इति तस्य आशयः। अग्रिमं सूत्रमस्ति प्रेष्य भ्रुवोः हविषः देवता संप्रदाने इति तत्र सूत्रमस्ति। किञ्चित् वैदिकः विषयः वेदसम्बन्धी यज्ञसम्बन्धी विषयः अत्र अस्ति। प्रेष्य भ्रुवोः हविषः संप्रदाने इति देवता संप्रदाने इति अर्थः। तत्र प्रेष्यश्च भ्रूश्च तयोः इतरेतरयोगद्वन्द्वः प्रेष्यभ्रुवौ इति समासः। प्रेष्यभ्रुवोः इति तयोः इति षष्ठी द्विवचनं प्रेष्यभ्रुवोः इति। पुनः देवता संप्रदानं यस्य स इति देवता संप्रदानम् इति विग्रहवाक्यं। देवता संप्रदानं यस्य स इति देवता संप्रदानं तस्मिन् इति देवता संप्रदाने इति विग्रहवाक्यं भवति। तस्मिन् इति देवता संप्रदाने। पुनः किमस्ति प्रेष्यभ्रुवोः इति षष्ठी द्विवचनम् अनन्तरं तत्र हविषः इति षष्ठी एकवचनान्तं देवता संप्रदाने इति सप्तम्यन्तम्। एवं तत्र त्रयः शब्दाः सन्ति। प्रेष्यभ्रुवोः इति षष्ठी द्विवचनं, हविषः इति षष्ठी एकवचनं, देवता संप्रदाने इति सप्तमी एकवचनम् एवं तत्र अस्ति। तत्र अग्रे वयं पश्यामः, अनुवृत्तिं पश्यामः। अत्र पश्यतु कर्मणि इति अनुवर्तते, शेषे षष्ठी इति अनुवर्तते। प्रेष्यभ्रुवोः हविषः देवता संप्रदाने इति। तत्र प्रेष्य अनन्तरं तत्र भ्रुव इति शब्दद्वयमस्ति। तद् वस्तुतः प्रेष्य इत्युक्ते इष्यतेः इति तत्र इषगतौ इति धातु। इषगतौ इति धातु। इषगतौ धातोः प्र उपसर्गपूर्वक इषगतौ इति तत्र प्रापूर्वक इषद्गतौ इति तत्र दिवादिगणे पठित इष धातुः अस्ति। इष धातोः प्रयोगः अन्यत्रापि अस्ति। तत्र पश्यतु इषगतौ इति अस्ति। पश्यतु एतद् धातुः अस्ति इष गतौ इति दिवादिगणेपि अस्ति, इष आभीक्ष्णे इति क्र्यादिगणे अपि अस्ति, इष इच्छायाम् इति तुदादिगणेपि अस्ति। तर्हि तेषां भिन्नभिन्नरूपाणि अपि भवन्ति। तर्हि कः इष धातुः अत्र स्वीकर्तव्यः इति दर्शयितुमेव आचार्यः सूत्रे प्रेष्य इति दत्तवान्। तत्र ष्यन् विकरणप्रत्ययं दर्शितवान्। तस्मात् इष धातोः अत्र कः अर्थः? ष्यन् विकरणप्रत्ययः दिवादिगणपठित एतत् तत्र अस्ति। तत्र इष्यति इति अस्ति। तत्र इष्यति इति एतदेव तत्र आचार्यस्य मतम्। अन्य इष धातवः न सन्ति। एतदेव तत्र अस्ति। तत्र पश्यतु तस्य एवं लोट्लकारे इष्य इति मध्यमपुरुष एकवचनम् इष्य। प्र उपसर्गपूर्वक इष्य प्रेष्य इति भवति। प्रेष्य इति तत्र
एतस्यैव उल्लेखः अत्र दत्तः। पश्यतु, प्रेष्य इति इष्यतेः दैवादिकस्य लोन् मध्यमपुरुषस्य एकवचनम् इति तत्र अर्थः। तदेव काशिकायाम् उक्तं। प्रेष्य इति इष्यतेः दैवादिकस्य इति दिवादिगणपठितस्य इष धातोः लोट् मध्यमपुरुषस्य एकवचनं रूपम्। तत्साहचर्यात् भ्रुविरपि तत्र तद्विषये एव गृह्यते। एतयोः द्वयोः अपि अर्थः समानार्थे प्रयुज्यते, वेदेषु प्रयुज्यते। तत्रापि एवमेवं ब्रूहि इति, तत्र ब्रूहि इति भवति। एष्य अनन्तरं प्रेष्य अनन्तरं ब्रूहि इति अस्ति। ब्रूहि इत्यपि तत्रापि लोट्लकारस्य मध्यमपुरुष एकवचनं ब्रूहि इति तत्र अस्ति। तर्हि एतयोः द्वयोः प्रयोगे इत्यर्थः। प्रेष्य भ्रुवोः प्रयोगे, कुत्र प्रयोगे, कस्मिन् प्रयोगे? देवता संप्रदानके अर्थे वर्तमानयोः। एतयोः द्वयोः कस्मिन्? देवता संप्रदानार्थकं। यत्र यज्ञेषु देवता संप्रदानम् इति अर्थः यत्र भवति तस्मिन् सन्दर्भे, सर्वत्र न भवति। यत्र केवलं देवता संप्रदानं भवति तत्र एवं यज्ञेषु तत्र अध्वर्यु प्रेरणात्मकं कथयति किमपि तत्र इति अर्थः। यज्ञसम्बन्धी विषयः। तत्र मैत्रावरुणयागं सामान्यतः तत्र एकम् उदाहरणमस्ति। मैत्रावरुणयागस्य एकं वाक्यं तत्र दत्तमस्ति। अग्नये छागस्य हविषः वपायाः मेधसः प्रेष्य इति एकं वाक्यम्। अग्नये छागस्य हविषः वपायाः मेधसः अनुब्रूहि इति अपरं वाक्यम्। इति उभयोरपि धातोः उदाहरणं तत्र दत्तमस्ति। ब्रूहि अनन्तरं तत्र किमस्ति? अनुब्रूहि अनन्तरं प्रेष्य। तथा एतयोः धातोः कस्मिन् अर्थे? देवता संप्रदाने अर्थे। इत्युक्ते देवता संप्रदानं यस्य इति। देवता संप्रदानार्थे तत्र किं भवति? कर्मणि षष्ठी भवति इत्यर्थः। कर्मणः हविषः वाचकात् शब्दात् षष्ठी भवति। तत्र कर्मणः कर्म भवति प्रेष्य इत्यस्य कर्म फलाश्रयः, अनुब्रूहि इत्यस्य कर्म फलाश्रयः, परन्तु हविर्वाचकशब्दः हविषः हविर्वाचकशब्दानां तत्र किं भवति? हविषः इत्युक्ते हविषः वाचकात् शब्दात्, अर्थात् हविषवाचकः यः शब्दः भवति तत्र हविरूपेण, तत्र यज्ञे हविर्रूपेण यत्किमपि तत्र यच्छति प्रयच्छति तस्मात् वाचकशब्दात् किं भवति? षष्ठी विभक्ति भवति इत्यर्थः। तत् देवता संप्रदानार्थः इष धातु प्रेष्य इति प्रेष्य इत्यस्य प्रयोगे ब्रू धातोः प्रयोगे च तत्र किं भवति इत्युक्तं? तत्र कर्मणः शेषत्व विवक्षायां तत्र षष्ठी भवति इत्यर्थः। अत्रापि अनुवर्ति अस्ति। कर्मणि इति अनुवर्तते, शेषे षष्ठी इति अनुवर्तते। विषयः समानः एव चलति, तत्र भेदः नास्ति। केवलं प्रतिपदविधिः अस्ति। सर्वत्र प्रतिपदविधिः भवति। एकैकं पदं स्वीकृत्य तत्र विधिः अस्ति। विषयः तु समानः। कर्मणः षष्ठी भवति इति विषयः समानः। अत्रापि कर्मणः षष्ठी भवति। कस्य कर्मणः षष्ठी भवति? हविर्वाचकशब्दस्य षष्ठी भवति। हविषः वाचकशब्दात् षष्ठी भवति। कस्मिन् प्रयोगे? क्रियापदं किं भवति? प्रेष्य अथवा ब्रू इत्यनयोः प्रयोगे इति स्पष्टमस्ति। तर्हि अत्र उदाहरणमस्ति। अग्नये, वस्तुतः अत्र एकं मतमस्ति तत्र शेषशब्दस्य अनुवृत्तिः अस्ति वा न वा इति। केषाञ्चन मतमस्ति अत्र शेषशब्दस्य अनुवृत्तिः नास्ति इति। तस्मात् कर्मणि षष्ठी इति केचन वदन्ति। इत्युक्ते कर्मणि षष्ठी इत्युक्ते तस्य आशयः एवमस्ति। कर्मणि षष्ठी इत्युक्ते तत्र कारकविभक्तिः अस्ति इति, कारकषष्ठी अस्ति इत्यपि एकं मतमस्ति तत्र। अस्तु नाम तत्र कर्मणः इति परिवर्तितमस्ति। अत्र सूत्रार्थे कर्मणः इति मूलतः कर्मणि इति अनुवर्तते, सप्तमी अस्ति। तद् वस्तुतः विभक्तिपरिणामं कृत्वा
विभक्ति किञ्चित् परिणम्य तत्र किं कर्मणः इति तत्र प्रयुज्यते। कर्मणः इति तत्र षष्ठी विभक्ति विपरिणामः इति अस्ति। उदाहरणम् एतदस्ति अग्नये छागस्य हविषः वपायाः इति अस्ति। अग्निदेवतामुद्दिश्य छागः इति तत्र केचन शब्दाः भवन्ति। तत्र छागः इत्युक्ते छागः इति उदाहरणमस्ति। छागः इति अजः इत्यर्थः। छागः इति अजः, यदा बक्रा इति वदति छागः। तद् यदा वैदिकयज्ञेषु पशुबलि इति तु अस्त्येव। पशुबलिविषयः एषः। यदा तत्र किं करोति, तत्र मेधस् इति अस्ति। हविष् इत्युक्ते वयं जानीमः, देवतानां कृते यज्ञे यत् समर्प्यते, यद् यच्छति तद् हविष् इति द्विपदेन उच्यते। मेधस् इति शब्दः अस्ति। मेधस् इति एक शरीरभागः, यथा अजस्य मेधस् इति भवति। वस्त्रखण्डसदृश समान मांसविशेषः मेधस् इति शरीरे भवति। वपा इत्यपि तदेव अस्ति। वपा इत्यपि एतेषां मारणानन्तरं यत् निष्कासयति तद् वप इति तत्र एकविशेषः। तत्र वपा इति शब्दः प्रसिद्धः। यज्ञेषु मीमांसाशास्त्रेषु वपा इति वपाकरणम् इत्यादि शब्दाः वेदेषु यज्ञ मीमांसाशास्त्रे एतत् सर्वं प्रसिद्धमस्ति। तर्हि तस्य एवमस्ति, अग्नये छागस्य हविषः वपायाः मेधसः तत्र प्रेष्या इति अस्ति। तत्र किमस्ति इत्युक्ते तत्र वपायाः मेधसः अग्निदेवतामुद्दिश्य छागस्य वपा अनन्तरं मेधस् इति रूपस्य हवि तद् ददातु इति प्रकटयतु इति तत्र अर्थः। अध्वर्योः प्रेरणात्मकं कथनमस्ति एतद् यज्ञे। तत्र पश्यतु, मेधः अनन्तरं स्वपा इति शब्दद्वयम्। एतत् शब्दद्वयमपि तत्र किमस्ति, शब्दद्वयमपि हविर्वाचकशब्दः। अर्थात् मेधस् तदपि हविः अस्ति, तत्र समर्पयति यज्ञे। मेधस् अनन्तरं वपा, एतद्द्वयमपि तत्र हविष्वाचकशब्दः अस्ति। शब्दद्वयं तत्र प्रेष्य इति क्रियापदमस्ति। देवता सम्प्रदानमस्ति। अग्निदेवतामुद्दिश्य एतत् करोति। तदेव अग्नये किं किं हविर्रूपेण यच्छति, मेधस् अनन्तरं वपा, क्रियापदमस्ति प्रेष्य, देवता सम्प्रदानमस्ति। तर्हि यत् प्रेष्य इत्यस्य क्रियापदस्य फलाश्रयः वपा अस्ति, मेधस् अस्ति। उभौ अपि कर्मशब्दौ, उभौ अपि कर्मकारकौ। अत्र प्रेष्य इति क्रियापदं, तस्य फलाश्रयः अस्ति एतद्वयम्। एतयोः द्वयोरपि तत्र का संज्ञा भवति, कर्मसंज्ञा भवति। परन्तु अत्र अनेन सूत्रेण कर्मसंज्ञायाः अविवक्षा अनन्तरं तत्र षष्ठी भवति इति उक्तम्। तस्मादेव तत्र वपायाः इति अनन्तरं मेधसः इति तत्र षष्ठी विभक्ति प्रयोगः। वपायाः इति षष्ठी, मेधसः इति षष्ठी इति अनेन सूत्रेण विशेषविधानेन तत्र कर्मणः षष्ठी भवति इति एतयोः द्वयोः षष्ठी। छागस्य इत्यत्र शेषे षष्ठी। छागस्य इत्यत्र शेषे षष्ठी भवति। किमर्थं, सम्बन्धसामान्यं। छागस्य वपा, छागस्य मेधस् इति तत्र तु अनेन सूत्रेण नास्ति। तत्र तु छागस्य इत्यत्र सामान्यतः षष्ठी शेषे इति तत्र सम्बन्धसामान्ये षष्ठी भवति इत्यर्थः। तत्र एवमस्ति, तत्र एकं प्रेरकवचनं कथयति। तत्र कः, होता यक्षदग्निं छागस्य वपायाः मेधजुषतां हविर्होत यचा इति उदाहरणानि सन्ति। तत्र यथेष्टं तत्र उदाहरणानि एतस्मिन् विषये उदाहरणानि सन्ति।
कुत्र वेदे वेदेषु एतादृश उदाहरणानि यथेष्टं सन्ति इत्यर्थः। एवमेवम् अपरम् उदाहरणमपि एवमेवमस्ति। अग्नये छागस्य हविषः वपायाः मेधसः अनुब्रूहि इति अस्ति। समानमेव अस्ति। तत्रापि एवं तत्र अनुपूर्वक ब्रूञ्यव्यक्तायां वाचि इति धातु ब्रूञ्यधातु व्यक्तायां वाचि इत्यर्थे अनु इति उपसर्गपूर्वक ब्रूञ्यधातोः प्रयोगः अत्रापि एवमेवमस्ति। हवि वप मेधस् एतेभ्यः त्रिभ्यः किं भवति? एतत्त्रयमपि हविष्वाचकशब्दः। हविष् वप हवि वप मेधस्। तर्हि एतेभ्यः त्रिभ्यः अनेनैव सूत्रेण षष्ठी विभक्ति भवति इत्यर्थः। तत्रापि एवमेव हविषः वपायाः मेधसः इति छागस्य वपायाः मेधसः हविषः अनुब्रूहि इति। तत्र छागस्य इत्यत्र यथा पूर्वं शेषषष्ठी भवति। छागस्य इत्यत्र शेषषष्ठी भवति इति तदेकं वैदिकः विषयः याज्ञिकः विषयः तावदेव तस्य विवरणं कर्तव्यमस्ति। प्रेष्यभ्रुवोः हविषः देवता संप्रदाने इति सूत्रं। तत्र सूत्रार्थं पुनरेकवारं पश्यामः। पश्यतु, देवता संप्रदानके अर्थे वर्तमानयोः प्रेष्यभ्रुवोः कर्मणः हविषः वाचकात् शब्दः षष्ठी भवति। अग्नये छागस्य हविषः मेधसः प्रेष्य अनुब्रूहि इति तत्र अस्ति विवरणम्। एतावदेव तस्य विवरणमस्ति। सामान्यम् एतदस्ति। अपर एतस्मिन् विषये अधिकज्ञानाय भवता मीमांसा ग्रन्थाः द्रष्टव्याः भवन्ति। अत्र केवलं प्रयोगमात्रम् अत्र प्रतिपादनम् अस्माकम् उद्देशः। याज्ञिकवर्णनम् अस्माकम् अत्र विषयः नास्ति इति कृत्वा तत्र वयम् अग्रे गच्छामः। यज्ञसम्बन्धी विषयाणां ज्ञानाय भवता मीमांसा ग्रन्थाः श्रोतव्याः इत्यर्थः। अग्रिमं सूत्रमस्ति कृत्वोऽर्थप्रयोगे काले अधिकरणे इति अग्रिमं सूत्रम्। कृत्वा अर्थप्रयोगे काले अधिकरणे इति तत्र भवति सूत्रम्। तत्र पश्यामः वयम्। एवमस्ति। कृत्वोऽर्थप्रयोगे इति एकं पदमस्ति अत्र। कृत्वोऽर्थः इत्युक्ते कृत्वसुच् इति एकः प्रत्ययः अस्ति। कृत्वसुच् इति संख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसुच् इति एकं सूत्रं। तेन सूत्रेण यत्र क्रियायाः अभ्यावृत्तिः भवति, गणना भवति, एकवारं द्विवारं त्रिवारम् इत्यादि गणना यदि भवति क्रियायाः, तत् सूचयितुं कृत्वसुच् इति प्रत्ययः भवति। उदाहरणाय यदा पञ्चकृत्वा इति एकः प्रयोगः। पञ्चकृत्वा इत्युक्ते स पञ्चवारं करोति इत्यर्थः। पञ्चकृत्वा इति तत्र क्रियाभ्यावृत्तिगणना अस्ति। एक एव क्रिया, तस्याः अभ्यावृत्ति, पुनः पुनः तस्य आवृत्ति इति अभ्यावृत्ति तस् दर्शयितुं कृत्वा कृत्वसुच् इति प्रत्ययः भवति। तत्र एवमस्ति, क्रियायाः संख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसुच् इति एकः प्रत्ययः। तदेव तत्र दत्तमस्ति कृत्वा इति। कृत्वोऽर्थप्रयोगे कृत्वसुच् इति प्रत्ययस्य प्रयोगे कृत्वसुच् इति प्रत्ययस्य अर्थः इव अर्थः येषां ते तादृश प्रत्ययान्तशब्दानां प्रयोगे इत्यर्थः। प्रत्ययग्रहणेन तदन्तग्रहणं स्वीकरणीयम्। कृत्वसुच् इति तस्य विग्रहवाक्यं पश्यामः। कृत्वोऽर्थप्रयोगे इत्यस्य विग्रहवाक्यम् एवमस्ति। कृत्वसुच् प्रत्ययस्य अर्थः इव अर्थः येषां ते इति कृत्वोऽर्थाः इति तस्य विग्रहवाक्यम्। कृत्वसुच् प्रत्ययस्य
अर्थः इव अर्थः येषां ते इति कृत्वोऽर्थः तेषां प्रयोगः कृत्वोऽर्थप्रयोगः तेषां प्रयोगः कृत्वोऽर्थप्रयोगः तस्मिन् कृत्वोऽर्थप्रयोगे इति तस्य विग्रहवाक्यं। पुनरेकवारं कृत्वसुच् प्रत्ययस्य अर्थः इव अर्थः येषां ते कृत्वोऽर्थाः तेषां प्रयोगः कृत्वोऽर्थप्रयोगः तस्मिन् कृत्वोऽर्थप्रयोगे बहुव्रीहि गर्भ तत्पुरुषः समासः अस्ति। तत्पुरुषः अपि अस्ति बहुव्रीहिरपि अस्ति। कृत्वोऽर्थप्रयोगे इति सप्तम्यन्तं पदम्। काले इति तत्र सप्तमी एकवचनम्, अधिकरणे इत्यपि सप्तमी एकवचनं, शेषे षष्ठी इति अत्र अनुवर्तते। तत्र एवमस्ति कृत्वसुच् अनन्तरं तदर्थक अन्यप्रत्ययानां प्रयोगः, तदेव कृत्वोऽर्थानां प्रयोगे कालवाचिन्यधिकरणे शेषे षष्ठी। अत्र अधिकरणार्थे षष्ठी भवति। कस्मिन् अधिकरणे? कालवाचिनि अधिकरणे। यत्र अधिकरणं कालवाचक अधिकरणं भवति। यदा यदा कालः मासः, मासः सप्ताहः, दिनम्, अहन् इत्यादि कालवाचक शब्दाः यत्र भवन्ति तत्र कालवाचिनि अधिकरणे अर्थे शेषे षष्ठी स्यात् इति। केषां प्रयोगे? कृत्वोऽर्थानां प्रयोगे इत्यर्थः। तर्हि तत्र के प्रत्ययाः भवन्ति? तत्र सामान्यतः प्रत्ययद्वयमस्ति। कृत्वसुच् इति प्रत्ययः अस्ति। अनन्तरं द्वित्रिचतुर्भ्यः सुच् इति अपरः एकः प्रत्ययः अस्ति, सुच् प्रत्ययः। तद् केभ्यः भवति? द्वि त्रि चत्वारि एतेभ्यः सुच् इति प्रत्ययः भवति। सोऽपि कृत्वार्थः प्रत्ययः, सुच् प्रत्ययः। सूत्रं द्वित्रिचतुर्भ्यः सुच् इति अस्ति। यदा एतत् सर्वम् अत्र अस्ति, भवतां कदाचित् अत्र दत्तं स्यात्, एकवारं पश्यामः। कृत्वोऽर्थानाम् इति कृत्वसुच् प्रत्ययस्य अर्थ एव अर्थः। तत्र येषां ते कृत्वोऽर्थाः तत्र पश्यतु। एतत् कृत्वसुच् इति तत्र पश्यतु सूत्रं संख्यायाः क्रियाभ्यावृत्तिगणने कृत्वसुच् इति इह षष्ट्या शेषे पुनर्विधानं समासः। पश्यतु तत्र पञ्चकृत्वा इति उदाहरणं। पञ्चकृत्वा अह्नः भोजनम् इति उदाहरणम् अस्ति। पञ्चकृत्वो अह्नः भोजनम् इत्युक्ते तत्र पञ्चवारं पञ्चकृत्वः अह्नः भोजनं, पञ्चशब्दः पञ्चन् शब्दः, पञ्चन् शब्दात् कृत्वसुच् इति प्रत्ययः भवति। कृत्वसुच् प्रत्ययः भूत्वा पञ्चकृत्वः इति रूपं भवति। पञ्चकृत्वः इत्यस्य पञ्चवारम् इत्यर्थः। अहन् इति कालवाचकः शब्दः। अहन् इति कालवाचकः शब्दः। तर्हि कालवाचक अहन् इति अस्ति, तत्र अधिकरणम् अस्ति। अर्थात् तस्य आशयः तत्र एकः पञ्चवारं दिने पञ्चवारं भोजनं करोति इत्यर्थः। पञ्चकृत्वो अह्नः भोजनम् इत्युक्ते दिने पञ्चवारं भोजनं करोति इति अस्ति। तर्हि अत्र अधिकरणं किमस्ति? दिने अहनि इति अस्ति अधिकरणं। कालवाचि अधिकरणम् अस्ति। अहनि इति कालवाचि अधिकरणम् अस्ति। कृत्वः इति पञ्चकृत्वः इति कृत्वसुचर्थः कृत्वसुच् प्रत्ययार्थ शब्दः अस्ति। तत्र पञ्चकृत्व इति तेन योगः अस्ति। तर्हि तत्र कालवाचक अधिकरणे तत्र किं भवति? अहनि इति तस्य स्थाने अह्नः इति षष्ठी भवति। पञ्चकृत्व अह्नः भोजनम् इति तत्र अहनि इत्यस्य सप्तमी वस्तुतः तत्र भवितव्यम् अधिकरणे, परन्तु तद् न कृत्वा तत्र किं भवति? षष्ठी विभक्ति विधीयते इत्यर्थः। इदानीं वयम् अत्र तिष्ठामः। एतस्य अवशिष्टं विवरणम् अहम् इदानीम् अग्रिमवर्गे अहं करिष्यामि।
शांतिमती शांति